Bhagavatam, Canto 3, Chapter 8. Bhagavatam സ്കന്ധം 3, അധ്യായം 8. മൈത്രേയ ഉവാച സൽസേവനീയോ ബദപൂർവംശോ യല്ലോകപാലോ ഭഗവത്പ്രധാനഃ ബഭൂവിദേഹാജിതകീർത്തിമാലാം പദേ പദേ നൂതനയസ്യ ഭീക്ഷ്ണം സോഹം നൃണാം ക്ഷുല്ലസുഖായ ദുഃഖം മഹദ്ഗദാനാം വിരമായ തസ്യ പ്രവർത്തയേ ഭാഗവതം പുരാണം യദാഹ സാക്ഷാത് ഭഗവാൻ ഋഷിഭ്യഃ ആസീനമുർവ്യാം ഭഗവന്തമാദ്യം സംഘർഷണം ദേവമഗുണ്ഡസത്വം വിവിത്സവസ്തത്വമതഃ പരസ്യ കുമാരമുഖ്യാ മുനയോന്വപൃച്ഛൻ സ്വമേവ ധിഷ്ണ്യം ബഹുമാനയന്തം യം വാസുദേവാഭിതമാമനന്ദി പ്രത്യഗ്ധൃതാക്ഷാംബുജകോശമീഷദുന്മീലയന്തം വിബുധോദയായ സ്വർദ്യുന്യുദാർദ്രൈः സ്വജടാകലാപൈരുപസ്പൃശന്ധശ്ചരണോവധാനം പത്മം യദർച്ചന്ത്യഹി രാജകന്യാ സപ്രേമനാനാ ബലിഭിർവരാർത്ഥാഃ മുഹുർഗൃണന്തോ വചസാനുരാഗസ്ഖലത്പദേനാസ്യ കൃതാനി തജ്ഞാഃ കിരീടസാഹസ്രമണിപ്രവേഗപ്രദ്യോതിതോദ്ധാമഫണാസഹസ്രം പ്രോക്തം കിലൈതദ്ഭഗവത്തമേന നിവൃത്തിധർമാഭിരതായതേന സനത്കുമാരായ സചാകപൃഷ്ഠഃ സാഖ്യായനായാംഗധൃതവ്രതായ സാഖ്യായനഃ പാരമഹംസ്യ മുഖ്യോ വിവക്ഷമാണോ ഭഗവദ്വിഭൂതിഃ ജഗാദസോസ്മദ്ഗുരവേന്വിതായ പരാശരായാധ ബൃഹസ്പതേശ്ച പ്രോവാചമഹ്യം സദയാലുരുക്തോ മുനിഃപുലസ്ത്യേന പുരാണമാദ്യം സോഹം തവൈതത് കഥയാമി വത്സ ശ്രദ്ധാലവേ നിത്യമനുവ്രതായ ഉദാപ്ലുതം വിശ്വമിദം തദാസീദ്യന്നിദ്രയാമീലിതദൃങ്യമീലയത് അഹീന്ദ്രതൽപേതിശയാനയേകൃതക്ഷണസ്വാത്മരതൗ നിരീഹഃ സ്വന്തഃശരീരേർപ്പിതഭൂതസൂക്ഷ്മകാലാത്മികാം ശക്തിമുദീരയാണഃ ഉവാസ തസ്മിൻ സലിലേ പദേ സ്വേ യഥാ നലോ ദാരുണിരുദ്ധവീര്യഃ ചതുർയുഗാനാം ച സഹസ്രമപ്സു സ്വവൻ സ്വയോദീരിതയാ സ്വശക്ര്യാ കാലാഖ്യയാ സാധിതകർമ്മതന്ത്രോ ലോകാനപീതാൻ ദദൃശേ സ്വദേഹേ തസ്യാർത്ഥസൂക്ഷ്മാഭിനിവിഷ്ടദൃഷ്ടേരന്തർഗതോർത്ഥോ രജസാതനീയാൻ ഗുണേന കാലാനുഗതേന വിദ്ധഃ സൂക്ഷ്യം തദാഭിദ്യതനാഭിദേശാത് സപത്മകോശഃ സഹസോദതിഷ്ഠത് കാലേന കർമ്മ പ്രതിബോധനേന സ്വരോചിഷാ തത്സലിലം വിശാലം വിദ്യോദയന്നർക്കയിവാത്മയോനിഃ തല്ലോകപത്മം സ ഏവ വിഷ്ണു പ്രാവിവിശ സർവഗുണാവഭാസം തസ്മിൻ സ്വയം വേദമയോ വിധാതാ സ്വയംഭുവം യം സ്മ വദന്തി സോഭൂത് തസ്യാം സ ചാംഭോരുഹകർണികായാമവസ്ഥിതോ ലോകമപശ്യമാനഃ പരിക്രമൻ വ്യോംനി വിവൃത്തനേത്രശ്ചത്വാരി ലേഭേനുദിശം മുഖാനി. तस्माद्युगान्धश्वसनावकूर्णजलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितकञ्चमुलोकतत्त्वं नात्मानमद्धा विददादिदेवः। कयेर्षयोऽसा वहमब्जपृष्ठ एतत्कुतो वाब्जमनन्यदप्सु अस्ति ह्यधस्तादिह किञ्चनैतदधिष्ठितं यत्र सदानुभाव्यम्। स इत्थमुद्वीक्ष्य तदब्जनाळनाडीभिरन्तर्जलमाविवेश नार्वागतस्तत्करनाळनाळनाभिं विचिन्वांस्तदविन्दताजः। तमस्य पारे विदुरात्मसर्गं विचिन्वदो भूत्सुमहांस्त्रिणेमिः। यो देहभाजां भयमीरयाणः परिक्षिणोत्यायुरजस्य हेदिः। ततो निवृत्तो प्रतिलब्धकामः स्वधिष्ण्यमासाद्य पुनः स देवः। शनैर्जितश्वासनिवृत्तचित्तोऽन्यशीददारूढसमाधियोगः। कालेन सोजपुरुषायुषाभिप्रवृत्तयोगेन विरूढबोधः। स्वयं तदन्तर्हृदयेव भादमपश्यतापश्यदयन्न पूर्वम्। मृणालगौरायदशेषभोगपर्यङ्क एकं पुरुषं शयानम् फणादपत्रायुधमूर्धरत्नद्युभिर्हदन्द्वान्धयुगान्धतो ये प्रेक्षां क्षिपन्तं हरितोबलाद्रे सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः। रत्नो दधारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः। आयामदो विस्तरतः स्वमानदेहेन लोकत्रयसङ्ग्रहेण। विचित्रदिव्याभरणां शुकानां कृतश्रियापाश्रितवेषदेहम्। पुंसां स्वकामाय विविक्तमार्गैरभ्यर्चदां कामदुःखाङ्घ्रिपद्मम् प्रदर्शयन्तं कृपया नखेन्दुमयूखभिन्नाङ्गुलिचारुपत्रम्। मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनादरबिम्बभासा प्रत्यर्हयन्तं सुनसेन शुभ्र्वा। कदम्बकिञ्चल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया निदम्बे। हारेण चानन्दधनेन वल्स श्रीवल्सवक्षस्थलवल्लभेन। परार्ध्यकेयूरमणिप्रवेगपर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्रमहीन्द्रभोगैरधिवीदवल्शम्। चराचरौ को भगवन्महीन्द्रमहीन्द्रबन्धुं सलिलोपगूढम्। किरीटसाहस्रहिरण्यशृङ्गमाविर्भवत्कौस्तुभरत्नगर्भम्। निवीदमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिं। सूर्येन्दुवाय्वग्न्यगमं त्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदम्। तर्ह्येव तन्नाभिसरःसरोजमात्मानमम्भश्वसनं वियच्च। ददर्श देवो जगदो विधादानादः परं लोकविसर्गदृष्टिः। सकर्मबीजं रजसोपरक्तः प्रजासि सृक्षन्नियदेव दृष्ट्वा अस्तौ द्विसर्गाभिमुखस्तमीड्यमव्यक्तवर्त्मन्यभिवेशिदात्मा। इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः।